श्री गुरुचरणं, श्री आदिशङ्करविरचितशिवा अष्टकं प्रभुं प्राणनाथं विभुं विश्वनाथं जगन्नाथनाथं सदानन्दभाजम् भवद्भव्यभूतेश्वरं भूतनाथं शिवं शङ्करं शम्भुमीशानमीडे गलेरुण्डमालं तनौ सर्पजालं महाकालकालं गणेशाधिपालम् जटाजूटगङ्गोतरङ्गैर्विशालं शिवं शङ्करं शम्भुमीशानमीडे मुदा माकरं मण्डनं मण्डयन्तम् महामण्डलं भस्मभूषाधरं तम् अनादिह्यपारं महामोहहारं शिवं शङ्करं शम्भुम् ईशानमीडे महाटाटहासं महापापनाशं सदा सुप्रकाशम् गिरीशं गणेशं महेशं सुरेशं शिवं शङ्करं शम्भुमीशानमीडे गिरिन्दात्मजा सङ्ग्रहीतार्ददेहं गिरौ संस्थितं सर्वदा सन्नगेहं परब्रह्मब्रह्मादिभिर्वन्द्यमानम् शिवं शङ्करं शम्भुम् ईशानमीडे कपालं त्रिशूलं कराभ्यां दधानं पदाम्भोजनं रायकामं ददानं बलिर्वर्धयानं सुराणां प्रधानम् शिवं शङ्करं शम्भुम् ईशानमीडे हरं सर्पहारं चिताभोविहारं भवं वेदसारं सदा निर्विकारं श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शम्भुम् ईशानमेडे स्तवं यः प्रभाते पठेत्सर्वदा भर्गभावानुरक्तः सपुत्रं धनं धान्यमित्रं कलत्रं विचित्रं समासाद्य मोक्षं प्रयाति विचित्रं समासाद्य मोक्षं प्रयाति इति श्रीशङ्करभगवत्पादेन विरचितं शिवाष्टकं सम्पूर्णम्